स्वस्ति श्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टदेवी स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः वृष्णिमातरः शुभं जावानो विदधे भुजर्मयः अग्निदिव्या मानवः सूरचक्षुः विश्वेनो देवा अवसानमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवङ्गुसत्तरो विद्यसे मादिदेवादितं जदायुः हरि ओम। महोदय धन्यवादं दहरामः। मुख्य सततं स्मरणीयं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहित समृद्धये भवतु तन् समर्पणम्। इदानीम् अस्माकं ध्येयमन्त्रेण कार्यक्रमः इतोपि अग्रसरं कुर्मः। इदानीं नितीशा देवीम् आह्वानं करोमि। नमस्ते। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैतं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवनं संस्कृतस्य कृते यजनम् आत्मानमाभूतं मन्ये वन्दे संस्कृतमातरम्। धन्यवाद। धन्यवादः। यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः। इदानीम् अस्यां सभायां स्वागतार्थं प्रबोधयितुं संयोजकाः तथा अध्यापकाः डॉक्टर रणजीत कुमार तिवारी महोदयान् अनुरोधे। मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं परमानन्दमाधवम्। आभास्य माध्यमेन युक्तः अस्मिन् कार्यक्रमे अस्माकं कुमारभास्कर वर्मा संस्कृत पुरातनाध्ययन विश्वविद्यालयस्य परम श्रद्धास्पदः यशस्विनः कुलगुरवः आचार्य प्रहलादराज जोशी महोदयः सभायां मञ्चे उपविष्टः विश्वविद्यालयस्य प्रियकरः कुलसचिवः डॉक्टर विकास भार्गव शर्मा महोदयः कार्यक्रमे अस्मिन् अस्मान् मार्गं दर्शयितुम् अस्मान् प्रेरयितुं वयं प्राप्तवन्तः स्मः। अस्माकं संस्कृतभारत्याः अखिल भारत बाल केन्द्र प्रमुखाः सन्ति। ते भवन्ति विजयवाड़ा निवासिनः। तत्र एएसआरआर एंड सीबीआर सर्वकारीय महाविद्यालयस्य संस्कृत विभागाध्यक्षः डॉक्टर उपद्रष्टा वेंकटरमणमूर्ति महोदयः। एते समग्र भारतवर्षे तत्र बालकेन्द्र चालनस्य मन्त्रं ददाति। एतेषां सर्वत्र एतत् प्रवासः भवति। महोदयः संस्कृतभारत्याः बहु प्राचीनः कार्यकर्तारः सन्ति। सहैव विराजमाना अस्ति मञ्चे भगिनी उपद्रष्टा अरुणाश्री महोदया। एषा महोदया संस्कृतभारत्याः आन्ध्रप्रदेशस्य आन्ध्रप्रदेशमितेः तत्र बालकेन्द्र प्रमुखरूपेण तत्र समग्र आन्ध्रप्रदेशे बालकेन्द्राणां सञ्चालनं कथं, तेषां तत्र नियन्त्रणं कथं तत्र छात्राणाम् एतद् विकासः एतस्मिन् विषये चिन्तारता भवति। पुनः
अत्र यदि उपस्थिताः तत्र व्याकरणविभागस्य आचार्यः डॉक्टर सुधाकर मिश्र महोदय, डॉक्टर चिरंजीवी अधिकारी महोदय, अन्ये प्रतिभागिनः, छात्राः, बान्धवाश्च अत्र मञ्चे अहं विस्मृतवान् संस्कृतभारती तत्र उत्तरसम प्रान्तस्य संगठन मंत्री महोदय अस्माभिः सह अस्ति। महोदयः तत्र श्रीमान भोजन शैक्यः अस्ति। एषः संस्कृतभारत्याः कार्यं समग्र असम प्रदेशे तत्र कथं तत्र गमिष्यति, सर्वत्र तस्य प्रसारणं कथं भविष्यति तस्मिन् विषये दृष्टारूपेण भवति अद्य अस्माभिः सह अस्ति। एतां सर्वान् प्रणम्य अहं किञ्चित् वक्तुम् इच्छामि कार्यक्रमविषये। कार्यक्रमोऽयं तत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य तत्र आर्थिक साहाय्येन तत्र भविष्यति चलति। यथा बालकेन्द्र चालकानां प्रशिक्षणं तत्र दीयते। वयं जानीमः अस्माकं विश्वविद्यालयपक्षतः 17 केन्द्राणि चलन्ति। तत्र केचन तु तत्र इदानीं मध्ये मध्ये छात्राः आगच्छन्ति, कारणम् अस्माकं पार्श्वे महोदय योजनाः सन्ति। योजनाभावे तत्र केचन छात्राः आगच्छन्ति, मासानन्तरं किं कुर्मः, किं पाठयामः। अस्माकं पार्श्वे पाठ्यक्रमस्य अपि समस्या अस्ति। महोदयाः आगताः सन्ति, अखिल भारत प्रमुख बालकेन्द्र प्रमुख महोदय, तेषां पुरतः अस्माकं एतदपि निवेदनमस्ति। पुनः एतावत् 17 कथं वयं गन्तुं शक्नुमः, कथम् एतत् रणनीतिः का भवेत्, तादृशविषये अत्र चिन्तनं, मन्थनं, योजना। पुनः ये पाठनं कर्तुं शक्नुवन्ति तादृशानां कृते किञ्चित् प्रशिक्षणस्य व्यवस्था भवतु। तदर्थं महोदयाः पुनः यदा भगिनी आगतवती अस्ति, भवताम् अहं स्वागतं करोमि। तत्र वयं जानीमः अस्माकं 650 जनाः 650 छात्राः तत्र अस्माकं बालकेन्द्रेषु पठन्ति स्म। किन्तु इदानीं तादृशी संख्या अपि नास्ति। ये चालनं कुर्वन्तः आसन् तेपि अनुत्साहिनः। तेषां विषये अपि चिन्तनम् अस्माभिः करणीयमस्ति। अस्माकं सौभाग्यमस्ति तत् विश्वविद्यालयस्य कृते किञ्चित् धनम् एतस्य निमित्तं तत्र वयं प्राप्तवन्तः स्म। केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः भवन्तः अत्र सर्वे समवेताः सन्ति। वयं दिनद्वयम् एतस्मिन् प्रशिक्षणे भवामः, सम्यक् चिन्तनं कुर्मः, अध्ययनं कुर्मः। पुनः अहं भवतां सर्वेषां कृते स्वागतम्, अभिनन्दनं, वन्दनं करोमि। संस्कृतस्य प्रसाराय बालकेन्द्रम् एकं मुख्यम् अस्त्ररूपेण अस्ति। अस्माकं यदा भारतवर्षे एमएपी मध्ये तत्र भारतीय ज्ञान परंपरा एतस्य शब्दस्य उच्चारणं सर्वत्र श्रूयते। किन्तु भारतीय ज्ञान परंपरायाः संवर्धनं, संरक्षणं, तस्य प्रचार प्रसारणं बालकेन्द्रतः एव भवितुमर्हति इति वयं चिन्तयामः। कारणं बालकेन्द्रेषु एव बालानां तत्र स्वभावः, बालानां व्यवहारः, बालानाम् आचरणं कथं भवेत् इति सर्वं तत्र अस्माकं बालकेन्द्रेषु एव पाठनं भवति। ते एव छात्राः अग्रे गत्वा संस्कृतरुचिम् अभिदर्श्य किञ्चित् संस्कृत अध्ययनं उद्यापनं कुर्वन्ति। तदर्थं बालकेन्द्रमिदम् एकं बालकेन्द्रं भारतवर्षस्य संस्कारवर्धनाय, बालेषु तत्र शक्ति संवर्धनाय, बालेषु तत्र संस्कार संस्कृति संरक्षणाय एव एक महामन्त्ररूपेण अस्ति। अहमधिकं न वदामि, किञ्चित् विलम्बः अस्माकं जातः अस्ति। अहं सर्वान् पुनः अभिनन्दनं, वन्दनं, अभिनन्द्य वन्द्य प्रणम्य अहमत्रैव विरमामि। धन्यवादः। धन्यवादः महोदय। यस्य उपस्थितौ कार्यसफलं सदा भवति। मन्याः कुलसचिवः एवं च अस्माकं कुलगुरवः इति सर्वदा अस्माकं कार्ये निमग्नाः, तथापि अस्माकं प्रेरणा यच्छन्ति। इदानीं वयं सदा नवसङ्कल्पं स्वीकृत्य वितरन्ति नवसन्देशान्।
रचयन्ति नव इतिहासं यथा अस्माकं कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य कुलगुरवः अस्मान् उद्घाटनसत्रे प्रबोधयन्ति महोदयं अनुरुन्धे अन्तर्जालीय माध्यमेन वयं पश्यामः। नमो नमः। नमः सर्वेभ्यः। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगत पितरौ वंदे पार्वती परमेश्वरौ। श्रूयते किल? श्रूयते श्रीमन्? महोदय श्रूयते। पुनरेकवारं कथयितुम् इच्छामि। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगत पितरौ वंदे पार्वती परमेश्वरौ। नमः सर्वेभ्यः। उपद्रष्टा वेंकटरमण मूर्ति महोदयाय एवं भगिनी अरुणा महोदयाय कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालये स्वागतम्। एवं उपद्रष्टा महोदयः एक एव आगतवान् प्रार्थितवान् आसम् अग्रिमपर्याये अवश्यमेव भगिन्या सह आगन्तव्यमिति। अस्माकं वचनस्य पालनं कृतमस्ति इति महोदयाय विशेषधन्यवादः। अत्र मया रघुवंशस्य प्रथमपद्यम् उल्लिखितं वागर्थमिव संपृक्तौ इति। सोद्देश्यं मया अस्य उल्लेखः कृतः, यतः अत्र अस्माकं पुरतः उपविष्टौ द्वावपि पार्वती परमेश्वरौ इव अत्र उपविष्टाः सन्ति। विशेषरूपेण बालकेन्द्रस्य सञ्चालनम् अस्माभिः विशेषरूपेण बालानां कृते संस्कृतमाध्यमेन संस्कारः, संस्कृतिः एवं जीवनमूल्यानाम् अध्यापनं क्रियते। तत्र केवलं संस्कृतभाषायाः अध्यापनम् एव लक्ष्यं न, मुख्य उद्देशं भवति बालेषु संस्कारः, जीवनमूल्यानि, ह्यूमन् वाल्यूस् इत्यादि विषये बहुत्र चर्चा क्रियते। नाम प्राथमिकस्तरादारभ्य उच्चशिक्षापर्यन्तम् अस्माभिः मूल्यानां शिक्षणं करणीयमस्ति। यदि तानि मूल्यानि बाल्यावस्थायाम् एव यदि वयं पाठयामः तर्हि छात्राः अग्रे तस्य अनुवर्तनं कर्तुं शक्नुवन्ति। अतः कारणात् बालेषु यदि अस्माभिः अभिरुचि उत्पादनं क्रियते, संस्कृत अध्ययनस्य अभिरुचिः यदि तेषु भवति, कालान्तरे ते विद्यालयेषु अपि संस्कृतं पठन्ति एवं शास्त्राणाम् अध्ययनार्थमपि एतादृश कुमार भास्कर वर्मा संस्कृत पुरातनाध्ययन विश्वविद्यालये अपि ते भागग्रहणम् अंशग्रहणं कर्तुं शक्नुवन्ति। अतः बालकेन्द्र सञ्चालनद्वारा बालेषु एतानि मूल्यानि अस्माभिः विकसयितुं शक्यते। बालकेन्द्रं यदि वयं पश्यामः, प्रात्यक्षिकं यदा पश्यामः तदा भाति एतत्तु अतीव सरलमस्ति, कोऽपि कर्तुं शक्नोति, अहमपि चालयितुं शक्नोमि इति अस्माकं मनसि चिन्तनं भवति। परन्तु बालकेन्द्रसञ्चालनम् एकं कौशलं भवति। कौशलम् आत्मसात् करणीयमस्ति। तर्हि आत्मसात्करणात् प्राग् गुरूपदेशः प्राप्तव्यः, दीक्षा अस्माभिः प्राप्तव्यः। तदर्थमेव समागतः अस्ति अस्माकम् उपद्रष्टमहोदयः एवं भगिनी। अस्माभिः ताभ्याम् अत्र दिनद्वयं यत् पाठनं क्रियते तत् समग्रमपि अवलोकनं करणीयं। यत्र यत्र जिज्ञासा भवति जिज्ञासानाम् अपि उपशमनं कृत्वा अस्माभिः तस्याः मार्गदर्शनं प्राप्तुं शक्यते। अतः अधिकं वक्तुं न इच्छामि। अत्र पुनरेकवारं बालकेन्द्रस्य उद्घाटनावसरे अहमपि सम्पृक्तः इति आत्मानम् आनन्दम् अनुभवामि। द्वयोः कृते पुनः स्वागतं ग्राहक्य तत्रैव विरमामि। जयतु भारतं, जयतु संस्कृतं। नमो नमः।
धन्यवादः महोदय। यस्य उपस्थितौ अस्माकं सर्वदा एव सर्वविधसमस्या भवति चेत् कार्यं सफलं भवति। अस्माकं श्रीमन्तः कुलसचिव महोदयः डॉक्टर विकास भार्गव शर्मा महोदयान् अनुरोधे कृपया अस्माकं प्रेरयन्तु आशीर्वचनं यच्छन्तु कृपया। মঞ্চত উপবিষ্ট অন্ধ্ৰপ্ৰদেশ বিদ্যালয়ৰ পৰা অহা ভেংকট ৰামমূৰ্তি মহোদয়, সংস্কৃতৰ শিশুসকলৰ প্ৰথম পাঠনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত পূৰ্ণশ্ৰী মহোদয়া, সমগ্ৰ উত্তৰ পূব ভাৰতৰ লগতে বিশেষকে অসমৰ সংস্কৃতৰ শ্ৰীবৃদ্ধিৰ কাৰণে অহৰহ কাম কৰি অহা সংস্কৃত ভাৰতীৰ সাংগঠনিক সম্পাদক অবেন শইকীয়া ডাঙৰীয়া, মঞ্চৰ সন্মুখত বহি থকা বিশ্ববিদ্যালয়ৰ পৰীক্ষাসমূহৰ নিয়ন্ত্ৰক তথা সৰ্বদৰ্শন বিভাগৰ বিভাগাধ্যক্ষ, লগতে সংস্কৃত বাল কেন্দ্ৰৰ সমন্বয়ক ডক্টৰ ৰঞ্জিত কুমাৰ তিৱাৰী মহাশয়, ডক্টৰ সুধাকৰ মিশ্ৰ মহাশয়, ডক্টৰ চিৰঞ্জীৱী অধিকাৰী মহাশয়, এই বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ ছাত্ৰীসকলৰ লগতে সংস্কৃত আটাইবিলাক বিভাগৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি যান্ত্ৰিক অসুবিধাৰ কাৰণে আমার সম্মানীয় উপাচার্য ডাঙৰীয়া এই বহুমূলীয়া ভাষণ আমি শুনাত কিছু হয়তো অসুবিধা পাইছো। এই চেগতে মই আমাৰ দূৰসংযোগ বিভাগৰ দ্বাৰা সংযুক্ত হৈ থকা বিশ্ববিদ্যালয়ৰ মুখ্য পৰামৰ্শদাতা আমাৰ আটাইৰে যিকোনো সময়ত আমি যিকোনো অসুবিধাৰ সন্মুখীন হলে যাৰ পৰা পৰামৰ্শ পাওঁ, যিকোনো কাৰ্য আমি সফল কাম হবলৈ অনুপ্ৰাণিত হওঁ, বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য প্ৰফেসৰ প্ৰহ্লাদ আৰ যোশী ডাঙৰীয়া, তেখেতকো মই ইয়াৰ পৰা অভিনন্দন জ্ঞাপন কৰিছো। আমাৰ এষাৰ কথা আছে যে যি মূলা বাঁধে তাৰ জোপাটোতে চিন, যে পাত তাৰ আগত বীজ, তাৰ পিছত পাতৰ পিছত এটা সময়ত গৈ মূলা। প্ৰাপ্তবয়স্ক হলে এগৰাকী প্ৰাপ্তবয়স্কই সমাজলৈ যিকোনো ধৰণৰ অৱদান আগবঢ়াব পাৰে, কিন্তু প্ৰাপ্তবয়স্ক হবৰ কাৰণে এখন সমাজক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে, এখন সমাজক বৌদ্ধিকভাৱে ভাষা সংস্কৃতি ইত্যাদি দিশত আগুৱাই লৈ যাবৰ কাৰণে আমি সমাজখনেই আমাৰ শিশুসকলক তৈয়াৰ কৰিব প্ৰয়োজন হয়। গতিকে শিশুসকলৰ মুখত আমি যি ভাষা সংস্কৃতি ব্যৱহাৰ আমাৰ সংস্কাৰ ধৰ্ম এই আটাইবিলাক কথা আমি এটা এটাকে সময়ে সময়ে আমি তেওঁলোকক দিবলৈ যত্ন কৰো। আৰু ভাৰতৰ যি দেৱভাষা সংস্কৃত ভাষা, এই ভাষাও শিশুসকলৰ মাধ্যমে দিয়েই গোটেই দেশত লাহে লাহে প্ৰৱৰ্তন কৰাৰ এটা নিৰন্তৰ চেষ্টা চলোৱা হয়। কাৰণ ভুকুতেই কওঁ নপকে, আজি যদি মোক সংস্কৃত কথা শিকাই দিয়া হয়, হয়তো মই কেইদিনমানৰ কাৰণে শিকিম, তাৰপিছত আকৌ হয়তো পাহৰি যাম। কিন্তু 5 বছৰ 6 বছৰ 7 বছৰ 8 বছৰ বা 10 বছৰৰ শিশু এটাক যদি হয় আৰম্ভণিতে সংস্কৃত ব্যাকৰণ সহ আমি যদি ভালকে শিকাই দিব পাৰো, তেতিয়াহ'লে তেওঁলোকে হয়তো আজীৱন এই ভাষাটো সুন্দৰভাৱে মনত ৰাখিব। যেনেকে আমাৰ মাতৃভাষা কোনেও কেতিয়াও পৰৱৰ্তী দিনত নতুনকে শিকাবলগীয়া নহয়, কাৰণ সেইটো আমাক মায়ে আৰম্ভণিৰ পৰা প্ৰথম দিনটোৰ পৰা আমাক শিকাই লৈ আহে।
পৰিয়ালত আমি সেই ভাষা শিকো, সমাজৰ যি স্তৰলৈ আমি যাওঁ সেই ভাষা আমি শিকো। গতিকে সংস্কৃত সাহিত্যৰ প্ৰসাৰ আৰু প্ৰচাৰত এই যিটো বাল কেন্দ্ৰ তাৰ যি অৱদান, তাৰ যি যোগদান, এইটো সঁচাকৈ শলাগিবলগীয়া। আৰু গোটেই ভাৰতবৰ্ষত বিভিন্ন মহিলোক ব্যক্তিয়ে, বৰেণ্য ব্যক্তিয়ে এই শিশুসকলক সংস্কৃতৰ জ্ঞান প্ৰদান কৰা, ভাষাটোৰ লগত পৰিচয় কৰোৱা, এনেকুৱা কামত নিৰন্তৰ ৰখি হৈ আছে। তেনেকুৱা দুগৰাকী মহান ব্যক্তিক আজি আমাৰ মাজত পাইছো। सर, आप लोग बहुत दूर से हमारा यूनिवर्सिटी में आए हैं, हमारा जो बाल केंद्र है उसको प्रोत्साहित करने के लिए इधर पधारे हैं। यूनिवर्सिटी की तरफ से आप दोनों को हम बहुत बहुत स्वागत करते हैं। तो আজিৰ যি অনুষ্ঠান, এই অনুষ্ঠানৰ যি মাহাত্ম্য যথেষ্ট গুৰুত্বপূৰ্ণ। ভৱেন শইকীয়া ডাঙৰীয়াই নিৰন্তৰ সংস্কৃতৰ প্ৰসাৰ আৰু প্ৰচাৰৰ কাৰণে কাম কৰি আহিছে, আমি দেখিছো। আৰু আমাৰ ৰঞ্জিত কুমাৰ তিৱাৰী মহাশয়েও আমাৰ যি ইউনিভাৰ্চিটিত আমাৰ উপাচাৰ্য ছাৰৰ নিৰ্দেশনা যি বাল কেন্দ্ৰ প্ৰতিষ্ঠিত কৰা হৈছিলে তাক সুন্দৰভাৱে সুচাৰুৰূপে পৰিচালনা কৰি আহিছে। আৰু আমাৰ ঋতুপৰ্ণা মোৰ সন্মুখতে বহি আছে, তেওঁলোকে শিশুসকলৰ কাৰণে যিখিনি কৰিছে আমি প্ৰত্যেকে দেখি আহিছো। ইয়াত ভাল লাগে যে মৰমৰ কণ ছাত্ৰ ছাত্ৰীসকল আহে, তেওঁলোকে সংস্কৃতত কথা ক'ব পাৰে, তেওঁলোকে সংস্কৃতত গান গাব পাৰে, সংস্কৃতত তেওঁলোকে নাটক কৰিছে, বিভিন্ন ধৰণৰ তেওঁলোকৰ যি সংস্কৃতত তেওঁলোকে নিজৰ মনৰ ভাৱ ব্যক্ত কৰাৰ যি কৌশল তেওঁলোকে কিন্তু খুব কম বয়সতে শিকি লৈছে। মই এই মঞ্চৰ পৰা বিশ্ববিদ্যালয়ৰ সংস্কৃত বাল কেন্দ্ৰৰ উত্তৰোত্তৰ কামনা কৰিছো। মই ভাবো এই বাল কেন্দ্ৰৰ জৰিয়তে আমাৰ নমাটি অঞ্চলৰ লগতে সমগ্ৰ নলবাৰী কিয় অসমৰ সকলো শিশুৰ লৈকে, সকলো অভিভাৱকলৈকে এটা বাৰ্তা প্ৰদান কৰিব, যি বাৰ্তাই হয়তো অনাগত দিনত আমাৰ নৱপ্ৰজন্মক, আমাৰ শিশুসকলক সংস্কৃত ভাষাৰ প্ৰতি, এই দেৱ ভাষাটোৰ প্ৰতি অধিক আগ্ৰহান্বিত কৰিব। বিশেষ ক'ব খোজা নাই, আজি এই পবিত্ৰ অনুষ্ঠান সুন্দৰভাৱে পৰিচালিত হ'ব বুলি কামনা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিছো। ধন্যবাদ। सचिवान महोदय, धन्यवाद। ग्रामे ग्रामे समस्त राष्ट्रे शाश्वत वातावरणं रचयितुं निपुणः सैनिकाः अस्माकं संस्कृते विराजमानाः। उत्तर असम प्रान्तस्य संघटनमन्त्रिणः श्रीमन्तः भवेन महोदयं आह्वानं करोमि। केवलं भवतः प्रबोधनेन अस्माकं प्रबोधनेन नमस्कार। वस्तुतः एषः कालः भाषणे च वा वक्तव्ये च कालः नास्ति। अस्माकं पुरतः अतिथयः सन्ति, तेषां यत् लक्ष्यम् अस्ति, यत् स्वीकृत्य ते अत्र आगतवन्तः, वयम् अधिकं प्राप्तुं वयं प्रयत्नं कुर्मः, तदर्थं वयम् अत्र समवेताः स्मः। अतः अस्माकम् अपेक्षया एतेषां महोदयानां पाठनस्य यत् अस्माकं वर्गस्य लक्ष्यमस्ति तत् अग्रे नयामर्थे उत्तमम् इति अहं चिन्तयामि। तथापि अहं वाक्यद्वयं वक्तुम् इच्छामि। वस्तुतः वर्गः अस्ति बालकेन्द्र शिक्षकाणां प्रशिक्षणं। शिक्षकाः ये भवन्ति तेषाम् एषः वर्गः। बालानां प्रशिक्षणं भिन्नं भवति, किन्तु तत्र यदा वयं पाठयितुं गच्छामः वयमेव बालाः। कारणं तेषां मुखे अपि भाषा नास्ति, अस्माकं मुखे अपि भाषा न्यूना अस्ति। अतः यदा किमर्थं न्यूना भवति भाषा अस्माकं मुखे इत्युक्ते वयम् अस्माकं लज्जा भवति, सङ्कोचः भवति, अशुद्धं वदामि चेत् भयं भवति इति कारणेन वयं परस्परं संस्कृतेन सम्भाषणं न कुर्मः इति कारणेन एषा एका समस्या अस्ति।
पुरतः ये बालाः भवन्ति ते तु किमपि न जानन्ति, अतः तेषां पुरतः निसङ्कोचं वयं संस्कृतं वक्तुम् एकम् अवसरं वयं यच्छामः। तत् निमित्तं वयमपि एकः बालः, तदर्थं तस्य उपयोगं वयं कर्तुं शक्नुमः। अपरं संस्कृत नवद्वीपः इति असमराज्यस्य नलबर्याम् इति वयं सर्वे जानीमः, सर्वे वदन्ति, किन्तु नलबर्यामेव अस्ति एषः विश्वविद्यालयः। विवेकानन्द महोदयेन उक्तमासीत्, एकः यत् बृहत् द्वीपः भवति सर्वत्र प्रकाशं करोति बृहत् द्वीपः, तस्य द्वीपस्य अधः अन्धकारः भवति। दीपः भवति बृहत् दीपः सर्वत्र प्रकाशः भवति, किन्तु तस्य आधारकारणेन अधः किं भवति, अन्धकारः भवति। तस्य अन्धकार निवारणाय यदि वयं तत्र एकं लघुदीपं ज्वालयामः, तत्र तत् बृहत् दीपस्य यः अन्धकारः अस्ति तत् अन्धकारः दूरः गच्छति। यः विश्वविद्यालयः अस्ति, संस्कृतमय विश्वविद्यालयः अस्ति, संस्कृत विश्वविद्यालयः अस्ति, तस्य अधः यः अन्धकारः अस्ति तत् अन्धकारस्य निवारणनिमित्तम् एकं बालकेन्द्रम् अस्माकं निमित्तं पर्याप्तं भवति। अतः एकैकं वयं सर्वे बालकेन्द्रं यदि चालयामः, विश्वविद्यालयस्य परितः यः अन्धकारः अस्ति, अन्धकारः अपि दूरे गच्छति। अन्यत् यत् किमपि भवतु वा न भवतु, बालाः संस्कृतं पठन्तु वा न पठन्तु, किमपि न चिन्तयन्तु, किन्तु मम मुखे संस्कृतं भवेत्, तत् निमित्तं भवन्तः स्वयमेव एकं बालकेन्द्रं चालयन्तु, अनन्तरं मुखे मम मुखे संस्कृतं भवतु इति वर्षद्वये अभ्यन्तरे भवन्तः तत् प्रयत्नं कुर्वन्तु इति निवेदनं कृत्वा मया यत् वक्तव्यमस्ति तत् अत्रैव विरमामि। जयतु संस्कृतं, जयतु महोदय, धन्यवादं ददामः। शिशुबालानां नृत्यकृतिवत्सनि इव युवतीनां मञ्चुभाषणे वृद्धगुरूणां वत्सलहृदये रचयिम संस्कृतभवनम्। अस्माकम् अखिल भारतीय बालकेन्द्र शिक्षक प्रशिक्षणः प्रमुखाः अस्माकं विराजन्ते। महोदयम् अनुरुन्धे कृपया आशीर्वचनेन वयम् अग्रसरामः। नमो नमः। रत्नाकरां कपरां हिमालयकिरीटी ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं, वन्दे संस्कृतमातरम्। स्वमातुलात् राज्यमेव देशः एव श्रेष्ठः, धर्मः एव श्रेष्ठः इति वदन्ति। श्वः प्रातः काले मुगलजनानाम् आक्रमणं भविष्यति, केवलं श्वः प्रातः एव। अद्य रात्रौ दुर्गस्य निर्माणं करणीयम् इति आदेशः आसीत्। तस्य पालनं कर्तुं मातुलस्य हस्ते दत्तमासीत्। मातुलः श्रामिकैः सह, सेवकैः सह किञ्चित् एव कार्यं कृत्वा अलसः भूत्वा तान् उक्तवान् आसीत्, एकस्याम् एव रात्रौ दुर्गस्य निर्माणं भवितुं शक्यते वा न शक्यते, अतः विश्रान्तिं स्वीकुर्मः इति उक्तवान् आसीत्। तदानीमेव आगतः आसीत् कः अस्सां प्रान्ते नलबरिना गौहत्यां विमानस्थानकस्य कम्पः भवेत्, तथा वक्तव्यं नाम कः? अरे लाचित पटरुकः। नाम किं? लाचित। लाचित नाम जानन्ति वा? कथं न जानन्ति वा? लाचित इति तस्य पितुः नाम किं? मातुः नाम किं? सर्वेपि एक आदेशः दत्तः वा? कैः अपि भाषणं न करणीयं, केवलं श्रोतव्यमिति। कः पालितवान्? तं कः पालितवान्? सत्यं मौनम् अङ्गीकृतवान्। पिता कः, माता का इति न जानीमः, परन्तु सः लब्धः अरण्ये कुत्रचित्। कस्मै लब्धं? कस्मै लब्धः सः? तस्य नाम किं? भवन्तः यं चिन्तयन्तु। सः अरण्ये गच्छन् आसीत्, एकत्र रोदनमासीत्, सः तत्र गतवान्, रक्तेन सिक्तः।
ला इत्युक्ते अस्माकं रक्तं चित् नाम आर्द्रितं रक्तेन अकस्मात् तस्य मुखात् लाचित् इति नाम आगतम् अकस्मात् आगतं सः वस्तुतः यः प्राप्तवान् तस्य नाम अहं न वदामि भवद्भिः सर्वं वक्तव्यम् अतः अहं स्थगयामि नो चेत् अस्माकं किं भवति गत्वा अध्ययनं कर्तुमेव अहं प्रेरणां ददामि निश्चयेन अद्य भोजनात् पूर्वं तस्य किञ्चित् एकं पुष्टात्मकं one page even तत्त्वा पठामि इति प्रेरणा भवेत् अतः अहं वदन् अस्मि सः तस्य सन्तानं नास्ति भगवता प्रदत्तः एषः इति बालकः तं बालकं स्वीकृत्य लाचित् इत्युक्तवान् कारणं किं सः अत्यन्तं शिशुः तदानीं जन्मजातः स्यात् शरीरं सर्वमपि रक्तेन सिक्तमासीत् लचित् इति अहं पठितवान् इति कारणेन वच्मि दोषः अस्ति चेत् मम एव नाम आसीत् परन्तु यदा तेन तस्य मुखात् नाम लाचित् इति आगतम् अनन्तरकाले ज्ञातमासीत् सार्थकनामधेयः शत्रूणां रक्तेन श्रावितम् आसीत् शत्रूणां संहारं कृत्वा सः तादृश लाचित् बडुकन् तस्य मातुलाय कार्यं दत्तमासीत् सः अलसः भूत्वा एवम् उक्तवान् कार्यं द्रष्टुं रात्रौ आगतवान् आसीत् लाचित् सर्वेपि निद्रावः भाषणं कुर्वन्तः आसन् किमभवत् कार्यं सर्वेपि मातुलं दर्शितवन्तः मातुलस्य समीपं गत्वा पृष्टवान् सः वदति एकस्यां रात्रौ दुर्गस्य निर्माणं सर्वथा असाध्यं तेन किं प्रयोजनम् अतः वयं स्थगितवन्तः अनुक्षणं सपदि संस्कृतभाषायां यानि पदानि सन्ति तत् सर्वं स्वीकुर्वन्ति एकक्षणमपि आलस्य विलम्बं विना सपदि खड्गं स्वीकृत्य मातुलस्य शिरः खण्डितवान् जानन्ति वा कारणं किं यः प्रेरणादाता अस्ति यः प्रोत्साहकरः अस्ति यः उपदेशकर्ता अस्ति यत् कार्यं करणीयमस्ति एतत् सर्वथा न क्रियते चेत् न सहनीयम् मातुलस्य अपेक्षया देशः एव श्रेष्ठः धर्मः एव श्रेष्ठः संस्कृतिः एव श्रेष्ठा इति स्व रक्तसमं मातुलम् एव मातुलस्य एव शिरः खण्डितवान् तादृश लचित् बडुकन् तेन सर्वे भीताः मातुलस्य शिरः खण्डनेन सर्वे श्रामिकाः भीत्या आलस्यं न सहते आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नाम शत्रुः अन्यः कोऽपि शत्रुः न बाह्यशत्रुः न आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः अतः आलस्यं न सहनीयं सपदि सैनिकाः उत्थाय श्रामिकाः सर्वे उत्थाय कार्यं समापितवन्तः विजयं प्राप्तवान् एषा घटना कदा गता कति वर्षाणि अभवन् 100 200 300 वदन्ति वा वदन्तु चतुश्शताधिकवर्षेभ्यः पूर्वं जातम् इदानीन्तनविषयः लचित् बडुकन् 400 जन्मशताब्दीतः अभवत् अतः तादृश अत्यद्भुतक्षेत्रम् आगतवान् आसम् अहं पूर्वमपि द्वित्रिवारम् आगमनमासीत् साक्षात् कुमारभास्कर विश्वविद्यालये प्रगतवर्षे बालकेन्द्रशिक्षणार्थं समागतः दिनत्रयम् अहमासम् भवतां बहूनां सहवासः लब्धः वेदिकायां विराजमानः कुलसचिवः उत्तरप्रान्तस्य सङ्घटनमन्त्री तथैव अस्माकं क्षेत्रमन्त्री तथैव विश्वविद्यालयस्य तिवारी महोदय येषां नामानि न जानामि तावत् ज्येष्ठाः मे प्रियभ्रातरः भगिन्यः सर्वेभ्यः अहं धन्यवादान् समर्पयामि संस्कृतभारत्याः कार्यम् 1919 वर्षे 1951 कर्नाटके केवलं 2 जनाः मिलित्वा यः तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठे इदानीं केन्द्रीय संस्कृत विश्वविद्यालय तदानीं राष्ट्रीय विद्यापीठ संस्कृत विद्यापीठ शिक्षा शास्त्री डिग्री शास्त्री पठन् आसीत् कृष्णशास्त्री महोदयः स्वमित्रेण सह अन्यैः सह विचिन्त्य ज्येष्ठानां समीपं गत्वा संस्कृतस्य प्रचारं कर्तुम् इच्छामि बाल्यतः राष्ट्रीय स्वयंसेवक संघस्य स्वयंसेवकः अस्ति
भाग्यवशात् अस्माकमपि 78 तः परिचितः अपि अस्ति, मम गृहमपि आगतवान्। अस्माकं मम सौभाग्यं किम् इत्युक्ते अहं संस्कृतपरिवारे जन्म प्राप्तवान्। तदानीम् अस्माकं गृहे संस्कृतभाषणं प्रचलति स्म। सोऽपि आनन्दितः, पत्राणि संस्कृतस्य कार्यं पिता करोति स्म, अतः सम्पूर्णविषयं जानामि अहम्। अतः सः ज्येष्ठानां समीपं गत्वा पृष्टवान्, अहमपि संस्कृताय कर्तुम् इच्छामि, किं करोति भवान्? पत्रिका निर्माणं करोमि, संस्कृतपत्रिका। सपदि प्रश्नः आसीत्, कः पठति? पत्रिका संस्कृतभाषायां पत्रिका निर्माणं तु भवति एव, मुद्रणं भवति एव, परन्तु कैः पठ्यते, केन पठ्यते? अथवा ये पठन्ति, अतः भवान् एवं चिन्तयतु, पठितॄणां निर्माणविषये चिन्तयतु। इतिहासं वयं जानीमः, प्रायशः बहवः अत्र प्रशिक्षणवर्गेषु सम्भाषणशिबिरस्य पृष्ठभूमिका इति विषये ज्ञातवन्तः। मासत्रयस्य कोर्स् न, इतोपि न्यूनम्, एकमासस्य, तदनन्तरं 15 दिनानाम् अन्ते 10 दिन सम्भाषणशिबिरस्य पाठ्यक्रमः अस्माकं पुरतः आगतः। 82 अहम् 83 मध्ये प्रशिक्षणं प्राप्य चतुरशीति 84 मध्ये प्रथमशिबिरं चालितवान् अहम्। इदमिदानीं गतमासे एव 207 उत्तर-200तमं शिबिरं चालितवान् अस्मि। आनन्देन वदन् अस्मि, अभिमानेन वदन् अस्मि। नाम प्राणभूतं कार्यं, मुख्यं कार्यं। भवान् प्रवासं करोतु, परिचयं करोतु, प्रचारं करोतु, सम्पर्कं करोतु, परन्तु मुख्यभूतं कार्यं न त्यक्तव्यम्। अतः अहम् उक्तवान् मम विषये 84 तः आरभ्य इदानीम् आगामि शिबिरस्यापि निर्णयः जातः। मार्च् 2 दिनाङ्कतः इदानीमेव वदन् अस्मि। पुनः मार्च् मासे अहं चालयामि, 10 दिनानि विजयवाटिकायां तिष्ठामि। अस्तु, अतः सम्भाषणशिबिरस्य आरम्भः जातः। पाठ्यप्रणाली आसीत्, पुस्तकस्य आवश्यकता अस्ति उत नास्ति। किञ्चित् श्वः सायङ्कालपर्यन्तम् अहं सर्वान् प्रार्थयामि, बालकेन्द्रस्य प्रशिक्षणमेतत्। पुराणस्य अथवा वेदानां गोष्ठी उपदेशः नास्ति, बालकेन्द्रं। सर्वे वयं के इदानीं वदन्तु, बालाः वदन्तु, अद्यतनबालाः एव श्वस्तननेतारः। अस्माकं दायित्वमस्ति कार्यम् अग्रे नेतुम्। अतः वयम् आनन्देन उत्साहेन वदामः, किञ्चित् कृपया प्रत्युत्तरं यच्छन्तु। अतः सम्भाषणशिबिरे पुस्तकस्य आवश्यकता अस्ति नास्ति? नास्ति। लेखन्याः आवश्यकता नास्ति, पठनस्य आवश्यकता नास्ति, लेखनस्य नास्ति, पठनस्य नास्ति। श्रवणं, भाषणं। मम नाम रमणमूर्तिः, भवतः नाम किम्? अभिनयं कुर्मः, मम नाम इति। सः, एषः, सा सरस्वती अभिनयपूर्वकं पाठयामि। अस्तु, नाम 10 दिन सम्भाषणशिबिरं तु 13 वर्षीयाणाम् उपरितनजनानाम्, अबोव 30 इयर्स् एज्। बालानां विषये का स्थितिः? अतः किञ्चित् 7-8 वर्षाणाम् अनन्तरं निर्णयः जातः, बालकेन्द्रम् इति आयामः आरब्धः। ततः आरभ्य एका प्रणाली आसीत् उत न, परन्तु बालेभ्यः पाठनीयं। कारणं किं? बाल्ये यदि महोदयः यद्यपि अस्सामी भाषायाम् उक्तवान्, 100% अहम् अवगतवान्। कदाचित् एकपदस्य, पदद्वयस्य, पदत्रयस्य अर्थं न जानामि चेदपि भावः, भाषाः भिन्नाः, परन्तु भावः एकः एव, समानः एव। अतः अहम् अवगतवान्, सर्वं सः उक्तवान्। बालकेन्द्रस्य प्राधान्यं वरेन् महोदय उक्तवान्, रणजित् महोदय उक्तवान्, सञ्चालक महोदय उक्तवान्, सर्वे उक्तवन्तः। सर्वेषां मनसि एषा एव भावना अस्ति, आगामिकाले कोऽपि एकः अपि बालः, बालिका किम्, अहं बाल्यकाले संस्कृतं न ज्ञातवान्, न पठितवान्, मम कृते कोऽपि न उक्तवान् इति बाधां न अनुभवतु, मा अनुभवतु इत्येव। अमेरिकायां प्रवासः आसीत् मम, संस्कृतभारत्याः एव 500 जनानां मेलनं जातं, भाषणम् अभवत्। बहवः उक्तवन्तः, वयं न जानीमः, अस्सां प्रान्ते जन्म प्राप्तवान्, गुजरात् प्रान्ते जन्म प्राप्तवान्, आन्ध्रप्रदेशे जन्म प्राप्तवान्, 20 वर्षेभ्यः अमेरिकायां निवसामि, गतवर्षे अमेरिकायां जातवान् संस्कृतभारतीं। पश्यतु, बाल्यकाले मम विद्यालये संस्कृतं न पाठितवन्तः, मम गृहे संस्कृतवातावरणं नासीत्, एवम् उक्तवन्तः। इदानीं सा स्थितिः नास्ति। गत
पञ्चचत्वारिंशत् वर्षेभ्यः संस्कृतभारत्याः कार्यं वर्धमानम् अस्ति। 28 विदेशेषु अपि कार्यं प्रचलति, उत्तमतया प्रचलति। यथा अस्माकं राज्येषु वर्गाः प्रचलन्ति, सम्भाषणशिबिराणि प्रचलन्ति, पत्रालये संस्कृतं प्रचलति, एवं सर्वविध कार्यं तत्रापि प्रचलति। अतः मित्राणि, संस्कृतभारत्याः आशयः यः अस्ति, संस्कृतं पुनः व्यावहारिकभाषारूपेण भवतु इति धिया प्रयतमानाः नैके ज्येष्ठाः। अहं पूर्वं सर्वेषां नामानि उक्तवान्, सर्वान् उक्तवान्। एकः मुख्यः अस्ति प्रह्लाद जोशी महोदयः, तिरुपतौ आसीत् इति कारणतः बहुकालतः मिलित्वा कार्यं कुर्वन्तः स्मः। अतः सः महोदयः, अनन्तरं अभिजित् महोदयः च कथञ्चित् अस्मिन् वर्षे बालकेन्द्रस्य कलनं करणीयम् इति उक्तवन्तः। मासत्रय पूर्वमपि एकवारं चर्चा जाता, अनन्तरं ततो गत्वा अद्य निर्णयः जातः। अतः वयं श्वः सायङ्कालपर्यन्तं केवलं मुख्यविषयः एकः अस्ति, उत्साहेन भागं स्वीकुर्मः। श्रवणार्थं न आगतवन्तः, सिद्धान्तं श्रोतुं न। एवं वदामः चेत् एकघण्टा अहं वदामि, एकघण्टा तावत् प्रयोजनं किमस्ति? ध्येयपूर्तिः भवति, प्रयोजनं भवति, परन्तु वयं पाठयितुं शक्नुमः वा? कथं पाठनीयं, कथा कथं वक्तव्या, अनन्तरं के विषयाः भवन्ति बालकेन्द्रे, ते विषयाः अस्सामी भाषया वक्तुं शक्यते खलु, हिंदी भाषया वक्तुं शक्यते, आङ्ग्लभाषया वक्तुं शक्यते, परन्तु संस्कृतभाषायां बालकेन्द्रं किमर्थं चालनीयं, कथं चालनीयं, किं चालनीयं, कथं चालनीयं, किमर्थं चालनीयम् इत्येते विषयाः उपदेशद्वारा न, बौद्धिकद्वारा न, क्रिया केवलम् उत्तरम्। अतः एतस्य उद्घाटनसत्रस्य समनन्तरमेव अस्माकं प्रशिक्षणस्य आरम्भः भवति। श्वः सायङ्कालपर्यन्तं सर्वेपि आनन्देन भागं स्वीकुर्मः। मनसि अहं 20-वर्षीया, 25-वर्षीयः, 50-वर्षीयः इति भावना मास्तु। अहं कश्चन बालः, इदानीम् अहं बालकेन्द्रं चालयामि। अहमपि आनन्देन उत्साहेन कूर्दनं कुर्वन् कोलाहलं कुर्वन्तः वयं सर्वेपि भागं स्वीकुर्मः। एतादृश सुवर्ण अवकाशं दत्तवन्तः अस्माकं प्रह्लाद जोशी महोदयेभ्यः, अन्ये कुलसचिवः, अन्ये संयोजकाः, सर्वेभ्यः अहं सादरं कृतज्ञतापूर्वक धन्यवादान् समर्पयामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः जगदामः। इदानीम् अस्माकम् अस्मिन् सत्रस्य अन्तिमे वयं विराजमानाः। इदानीं धन्यवादज्ञापनाय अध्यापिका लोपामुद्रा गोस्वामी महोदयाः नमस्ते। वयम् अस्य सत्रस्य अन्तिमे चरणे स्मः। सर्वादौ काव्यवचनानि निवेदयामः। वयम् अस्माकं विश्वविद्यालयस्य माननीयेभ्यः कुलगुरुमहोदयेभ्यः, प्रोफेसर् प्रह्लाद जोशीवर्येभ्यः, महोदयाः सर्वदा एव अस्मान् प्रेरयन्ति। अद्यापि महोदयाः अन्तर्जालीयमाध्यमेन अस्मभ्यम् आशीर्वचनं ज्ञापितवन्तः। अतः महोदयेभ्यः धन्यवादाः। तदनन्तरं धन्यवादं विज्ञापयामि अस्माकं विश्वविद्यालयस्य माननीयेभ्यः कुलसचिव महोदयेभ्यः, डॉक्टर विकास भार्गव शर्मा महोदयेभ्यः। पुनः तदनन्तरम् अस्मिन् सत्रे पुनः प्रशिक्षकत्वेन अस्यां कार्यशालायाम् उपस्थिताः सन्ति अखिल भारतीय बालकेन्द्र प्रमुखाः डॉक्टर मद्रेशा वेंकटरमण मूर्ति महोदयाः, पुनः अरुणाचल महोदयाः। उभयेभ्यः धन्यवादं विज्ञापयामि। ततः इतोपि उपस्थिताः सन्ति अस्मिन् सत्रे संस्कृतभारती उत्तर अस्मत्प्रान्तस्य संगठनमन्त्रिणः भवेश शैक्या महोदयाः। अहं महोदयेभ्यः अपि धन्यवादं विज्ञापयामि। पुनः अस्याः कार्यशालायाः संयोजकाः सन्ति मान्याः डॉक्टर रजत कुमार महोदयाः। महोदयेभ्यः अपि धन्यवादं विज्ञापयामि। सर्वविधव्यवस्थां दृष्टवन्तः। पुनः अत्र विभागतः मान्याः अध्यापकाः उपस्थिताः सन्ति।
आदौ व्याकरणविभागतः विभागाध्यक्षाः डॉक्टर सुधाकर विश्वविद्यालयः उपस्थिताः सन्ति तथा च व्याकरणविभागस्य एव अध्यापकाः डॉक्टर चिरञ्जीवी महोदयाः उपस्थिताः सन्ति साहित्यविभागस्य मान्याः विभागाध्यक्षाः डॉक्टर राहुल विजयवर्गीय महोदयाः उपस्थिताः सन्ति तथा च पुराणइतिहासविभागस्य विभागाध्यक्षाः विवेक आचार्य महोदयाः उपस्थिताः सन्ति पुनश्च ज्योतिषविभागस्य विभागाध्यक्षाः मान्याः डॉक्टर रमेश प्रसाद मिश्र महोदयाः उपस्थिताः सन्ति तेभ्यः सर्वेभ्यः धन्यवादं ज्ञापयामि पुनश्च अत्र प्रतिभागिनः सन्ति प्रतिभागिषु तु अस्माकं विश्वविद्यालयस्य अतिथि अध्यापकाः तथा च शोधछात्राः छात्राः सर्वे उपस्थिताः सन्ति विविधविभागतः छात्राः उपस्थिताः सन्ति तेभ्यः अपि धन्यवादं ज्ञापयामि पुनः धन्यवादं ज्ञापयामि अत्र उपस्थिताः चेत् अध्यापकाः साहित्यविभागस्य एव अध्यापकाः डॉक्टर छविला महोदयाः महोदयेभ्यः अपि धन्यवादं ज्ञापयामि पुनः अस्य सत्रस्य अद्य सञ्चालकत्वेन अस्ति डॉक्टर किरण माजी महोदयाः महोदयेभ्यः अपि कृतज्ञवचनानि अहम् अर्पयामि पुनः अस्माकं विभागस्य अध्यापकाः सन्ति शोधछात्राः सन्ति पुनश्च छात्राः सन्ति तेभ्यः सर्वेभ्यः धन्यवादं ज्ञापयामि पुनः अस्यैव सत्रस्य अद्य मङ्गलम् आचरितवान् लीलाजय अपि धन्यवादः पुनः इशिता सा अपि ध्येयमन्त्रम् उच्चारितवती तस्यापि धन्यवादाः पुनः अस्माकं प्रियछात्राः समाजसमक्षे अपि उपस्थिताः सन्ति पुनरावपि धन्यवादाः पुनः भास्कर शोभा महोदयाः अपि अत्र उपस्थिताः सन्ति व्यवस्थापकाः दृष्टवन्तः तेभ्यः अपि धन्यवादाः पुनश्च अत्र ये खलु प्रत्यक्षपरोक्षरूपेण अस्मिन् सत्रे सहायतां कृतवन्तः तेभ्यः सर्वेभ्यः धन्यवादं विधीय अत्र समापयामि धन्यवादाः पुनः महोदयामपि धन्यवादः अस्माकं प्रथम उद्घाटनसत्रस्य इदानीं समापनं कुर्मः शान्तिमन्त्रेण वयं शान्तिमन्त्रं